सायङ्काले वनान्ते कुसुमितसमये सैकदैश्चन्द्रिकायां त्रैलोक्य आकर्षणाङ्गं सुरवरकणिगा मोहनापाङ्गमूर्तिं सेव्यं शृङ्गारभावैः नवरसपरितैः कोपकन्यासहस्रैः वन्देऽहं रासकेळी रतमतिसुपकं वच्य गोपालकृष्णं पीताम्बरं करविराजितशङ्कुचक्रं कौमोदकी सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालये चम्मनिचं प्रतिभावयामि। मूकं करोति वाचालं पङ्गुं लङ्कयते क्रीं यत्कृपातमहं वन्दे परमानन्दमाधवं वन्दे नन्दव्रजस्त्रीणां पादरेणुम् अभीक्षणसः यासामरिगदोद्गीतं पुनादिभुवनत्रयं कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परब्रह्म पासतां प्रथो मम यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामकाः।